अथ चतुर्थोऽध्यायः सूर्यसूक्तम्। हरिः ॐ बिभ्राट्बृहत्पिबतु सौम्यं मध्वायुर्दधद्यगणपता बह्वीरुतं वातजूतो जो अभिरक्षतिक्मना प्रजाः पुपोखभुरुधाभिराजति उदुत्यञ्जातवेदसन्देवं वहन्ति केतवः दृशे विश्वाय सूर्यम् जेनापावकचक्षसा भूरन्यन्तञ्जनाौ अनु त्वां वरुण पश्यसि देव्यावद्वरधूहारतघोरथेन सूर्यत्वचा मध्वाजज्ञघो समञ्जाथे तं रत्नथायां वेनश्चितरं देवा नाम तं रत्नथा पूर्वथा विश्वथे मथा ज्येष्ठतातें वरेहि खगग्गो सर्भिदम् प्रतीचीनां मृजनन्दो हसे धुनिमासुन् जयन्तमनुजासु वर्धसे अयं वेनश्चोदय प्रश्निगर्भो ज्योतिर्रजायु रजसोऽभिमाने इममपागुसङ्गमे सूर्यस्य शिशून् न विपरामतिभिर्हन्ति चित्रं देवानामुदगादनीकं चक्षुर्मितरस्य वरुणस्याग्नेः आप्राद्या पृथिवी अन्तरिक्षगो सूर्य आत्मा जगतस्तस्थुखश्च आन इडाभिर्विदथे सुषस्ति विश्वा नरः सविता देव एतु अपि यथा जुवानो मत्सथानो विश्वं जगदभिपितवे मनीखा जददियकच्छवित्रहन्नुदगा अभिसूर्ज सर्वान्तदिन्द्रते वशे तरणिर्विश्वदर्शतो ज्योतिकृदसि सूर्य विश्वमाभासिरोचनम् तत्सूर्यस्य देवत्वन्तन्महित्वा वर्त्मामद्या कर्तोऽभिततघो सञ्जभार जदेदयुक्तः हरितः सदस्थाद्राद्राति वासन्तनुते सीमस्मै तन्मितरस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते द्यौरूपस्थे अनन्तमन्युदृषदस्य पाजः कृष्णमन्नधरितः सम्भरन्ति बड्माौ असि सूर्यबडा द्वितीयमहाौ असि महस्ते सतो महिमा पनस्यते धा देवमहां
असि बट्सूर्जस्रवसा महाव असि सतरा देव महाव असि मह्ना देवानामसुरजा पुरोहितो विभुज्योतिरदाभ्यम् श्रायन्त इव सूर्यभ्वेदिन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमा अद्या देवा उदिता सूर्यस्य निरग्गो हसः पिप्रेता निरवद्यात् तन्नो मित्रो वरुणो मामहान्तामदितिः सिन्धुः पृथिवी उत द्यौः आकृष्णेन रजसा भर्तमानो निवेशयन्नमृतामर्त्याञ्च हिरण्ययेन सविता रथेना देवो जाति भुवनानि पश्यन्ना अथ चतुर्थोऽध्यायः सम्पूर्णः। अथ चतुर्थोऽध्यायः।